उमासहस्रं त्रयस्त्रिंशस्तबकं 33rd chapter. सुधां किरन्तोऽखिलतापहारिणीं तमोहरन्तपटलेन रोचिषां श्रियं दिशन्तो दिशि दिश्य संशयां जयन्ति शीताद्रिसुतास्मिताङ्कुराः कृपाकटाक्षस्तव केन वा आप्यते महेशशुद्धान्तपुरन्द्रिकर्मणा निरन्तरं मन्त्रजपेन वामतेः विशोदनेनोत मनोर्पणेन वा विशोदनाद्देवि मथे प्रगृह्यसे मनोर्पणेनेश वधू प्रसीदसि जपेन मन्त्रस्य शुभस्य वर्धसे जगत्त्रयी धात्रिकलेबरान्तरे मनप्रतापस्य भवत्य संशयं प्रवर्धनं वैदिकमन्त्रचिन्तनं प्रशस्यते प्राणमहप्रदीपने दयान्विते तान्त्रिकमन्त्रसेविता तवाम्बिके तान्त्रिकमन्त्रमुत्तमं स्तवातिगं यः कनकाङ्गे सेवते विचित्रयन्त्रादिव वैद्युतं महः ततो विनिर्यद् भुवनं विगाहते न तस्य चेतो विकृतिर्वशे भवेत् न तस्य दृष्टिर्विषयैर्विकृष्यते न तस्य रोगैरपकृष्यते वपुः सवित्री यस्ते भजते महामनुम् स्मरन्ति मायां गगनाग्निशान्तिभिः सहाच्च भासा सहिताभिरम्बिके तथा रसग्नां द्रुहिणाग्निशान्तिभिः भनन्ति दोग्ध्रीं तु कषष्टबिन्दुभिः अभण्यताध्या भुवनेश्वरी बुधैः अनन्तरा मातरगादिकालिका प्रचण्डचण्डी परिकीर्तिता परा त्रयोप्यमीते मनवो महाफलाः उपाधिभूतं शुचिनाभसं रजो ददाति साक्षात् भुवनेश्वरी पदं तदाश्रया व्यापकशक्तिरद्भुता मनस्विनी काचन कालिकेरिता अमर्त्य साम्राज्यभृतः प्रवर्तिका विशाललोकत्रयरङ्गनर्तिका पराक्रमाणाम् अधिनायिकोच्यते प्रचण्डचण्डीति कला सवित्रिते स्मरन्मनुं रोदिति भक्तिमांस्तव प्रगृह्य पादं मुनिरम्बलम्बते फलं चिराय प्रथमसमाप्नुयात् परो मरन्दं पद एव विन्दति पदं तवान्विष्टमनेकदा मुदा हृदन्तरे स्पृष्टमिवेदमम्बिके पलायते दोहमनन्तरं शुचापरात्परे रोदिमि मन्त्रशब्दतः भणन्ति सन्तो मरुतां सवित्रिते महामनुं त्वत्पदभास्करातपं ततो हि मूलात् स्वर एष निर्गतः तपत्यगौघं जरयन् महोमयः सवित्रि साक्षाच्चरणस्य ते प्रभां विधारयं स्तज्जनिमूलमार्गणे मुहुर्मुहुः सोऽहमजेद्रुतोद्यमः पदामहर्षि रमणो बभानयम् अहं पदार्धो यदि चिल्लता तथा किमेष दोग्ध्रीमनुभावतो परः
अहं यदि प्राणनिनादवैखरी न कूर्च आख्यातुमसेति शक्यते। परे तु यां चेतनशक्तिम् आमनन्ति अभानि सा कुण्डलिनीति तान्त्रिकैः विलक्षणा नाम चमत्कृतिर्जडान् प्रतारयति आगमसारदूरगान् भवत्यखण्डानुभवप्रबोधिनाम् अतीव सूक्ष्मानुभवश्च योगिनां करं गताः सर्वविदाश्च शेरते महेश्वरी मन्त्र परस्य सिद्धयः सहस्रसङ्ख्यानि जनुं शिवा मम प्रियानि भक्तिस्तव चेद्भवे भवे तव स्मृतिं चेद्गलयेन्न सम्मदं करोति मोक्षोऽपि ममेश वल्लभे। विनैव दृष्टिं यदि सत्प्रशिष्यते न सत्तयार्थफलहीनयातया इदं तु सत्किन्वसतो विशिष्यते न तात मुक्तोपलयोस्तदाभिधा शुचां निवृत्तिर्यदि मुक्तिरिष्यते सुखप्रवृत्तिर्यदि नात्र विद्यते सदैव चेत्तत्र मतिर्न भासते जडं विमुक्ता वचसैव भिद्यते मतिः पराची व्यवहारकारणं भवेत् प्रतीची परमार्थसम्पदि उभे दिशौ यस्य मतिर्विगाहते पदा च मूर्ध्ना च स सिद्ध इष्यते दृढं पदं यस्य मथे सदान्तरे सनाधियोग्रेण बहिश्चरन्नपि सवित्रिमग्नस्त्वयि सम्प्रकीर्त्यते न तस्य संचरतोऽपि संसृतेः विचिन्तने चिन्तनशक्तिमद्भुतां विलोकने लोकनशक्तिमुज्ज्वलां प्रभाषणे भाषणशक्तिमुत्तमां निभालयं स्वां विषयैर्न जीयते विलोकमानस्य विलोकनं कवेः विलोक्यमानेषु विहाय सक्ततां विलोचने सन्निहिता निरन्तरं विधूतभीतिर्विबुधस्तुता शिवा अयं भयानां परिमार्जकः सतां समस्तपौपेघनिवारणक्षमः मनोज्ञवंशस्तगणो गणेशितुः मनोमहेशाब्ज दृशोद्धिनोत्पलं श्री उमये नमः श्री उमये नमः श्री उमये नमः।